सरस्वती नृत्यतु वाची में सदा स्वागतं शुभस्वागतं सर्वेभ्यः छात्रेभ्यः। सप्तमकक्षायाः त्रयोदशः पाठः अमृतं संस्कृतम् इति पाठं वयं पठन्तः स्मः। अद्य अमृतं संस्कृतम् इति पाठस्य अभ्यासं पठामः। प्रथमं पाठं पठित्वा अनन्तरम् अभ्यासस्य आरम्भं करिष्यामः। विश्वस्य उपलब्धासु भाषासु संस्कृतभाषा प्राचीनतमा भाषा अस्ति। भाषेयम् अनेकेषां भाषाणां जननीमता। प्राचीनयोः ज्ञानविज्ञानयोः निधिः अस्यां सुरक्षितः। संस्कृतस्य महत्त्वविषये केनापि कथितं भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा। इयं भाषा अतीव वैज्ञानिकी। केचन कथयन्ति यत् संस्कृतमेव संगणकस्य कृते सर्वोत्तमा भाषा। अस्याः वाङ्मयं वेदैः, पुराणैः, नीतिशास्त्रैः, चिकित्साशास्त्रादिभिश्च समृद्धमस्ति। कालिदासादीनां विश्वकवीनां काव्यसौन्दर्यम् अनुपमम्। कौटिल्यरचितम् अर्थशास्त्रं जगति प्रसिद्धमस्ति। गणितशास्त्रे शून्यस्य प्रतिपादनं सर्वप्रथमम् आर्यभटः अकरोत्। चिकित्साशास्त्रे चरकसुश्रुतयोः योगदानं विश्वप्रसिद्धम्। संस्कृते यानि अन्यानि शास्त्राणि विद्यन्ते तेषु वास्तुशास्त्रं, रसायनशास्त्रं, खगोलविज्ञानं, ज्योतिषशास्त्रं, विमानशास्त्रम् इत्यादीनि उल्लेखनीयानि। संस्कृते विद्यमानाः सूक्तयः अभ्युदयाय प्रेरयन्ति। यथा सत्यमेव जयते, वसुधैव कुटुम्बकं, विद्ययामृतमश्नुते, योगः कर्मसु कौशलम् इत्यादयः। सर्वभूतेषु आत्मवत् व्यवहारं कर्तुं संस्कृतभाषा सम्यक् शिक्षयति। केचन कथयन्ति यत् संस्कृतभाषायां केवलं धार्मिकं साहित्यं वर्तते। एषा धारणा समीचीना नास्ति। संस्कृतग्रन्थेषु मानवजीवनाय विविधाः विषयाः समाविष्टाः सन्ति। महापुरुषाणां मतिः, उत्तमजनानां धृतिः, सामान्यजनानां जीवनपद्धतिः च वर्णिताः सन्ति। अतः अस्माभिः संस्कृतम् अवश्यमेव पठनीयम्। तेन मनुष्यस्य समाजस्य च परिष्कारः भवेत्। उक्तञ्च अमृतं संस्कृतं मित्र, सरसं सरलं वचः, भाषासु महनीयं यत् ज्ञानविज्ञानपोषकम्। एवम् अस्माभिः अमृतं संस्कृतम् इति पाठः सम्यक् अधीतः अस्ति। संस्कृतस्य माहात्म्यं सम्यक् विज्ञातम् अस्ति। अद्य वयम् अभ्यासं सम्पादयामः। अभ्यासः अस्ति अमृतं संस्कृतम् इति पाठस्य अभ्यासः। प्रथमम् उच्चारणं कुरुताम्। उपलब्धासु, उपलब्धासु, उपलब्धासु। चिकित्साशास्त्रं, चिकित्साशास्त्रं। भूगोलशास्त्रं, भूगोलशास्त्रं। विद्यमानाः, विद्यमानाः। संगणकस्य, संगणकस्य। वैशिष्ट्यं, वैशिष्ट्यं। वाङ्मये, वाङ्मये। अर्थशास्त्रम्, अर्थशास्त्रम्। एतेषाम् अर्थमपि जानीमः। उपलब्धासु मीन्स् अवैलबल्। चिकित्साशास्त्रं मेडिसिन्, चिकित्साशास्त्रं मीन्स् मेडिसिनल् सैन्स्। भूगोलशास्त्रं, भूगोलशास्त्रं मीन्स् जियोग्रफी। विद्यमानाः, विद्यमानाः अवैलबल्। संगणकस्य कंप्यूटर, संगणकं मीन्स् कंप्यूटर। वैशिष्ट्यं विशेषता, स्पेशालिटी।
वाङ्मये, वाङ्मयं नाम साहित्यं, लिटरेचर. अर्थशास्त्रम्, अर्थशास्त्रं मीन्स् economics. द्वितीयः अभ्यासः, प्रश्नानाम् एकपदेन उत्तराणि लिखत. एकपदेन, आन्सर द क्वेश्चन्स विथ वन वर्ड. का भाषा प्राचीनतमा, विच इज द एंशियंट लैंग्वेज. का भाषा प्राचीनतमा. उत्तरं संस्कृत भाषा. द्वितीयः प्रश्नः, शून्यस्य प्रतिपादनं कः अकरोत्. Who defined zero? उत्तरं शून्यस्य प्रतिपादनं कः अकरोत्. उत्तरम् आर्यभटः, आर्यभटः. तृतीय प्रश्नः, कौटिल्येन रचितं शास्त्रं किम्. कौटिल्येन रचितं शास्त्रं किम्. What Kautilya did write? What did Kautilya write? उत्तरम् अर्थशास्त्रम्, अर्थशास्त्रम्. चतुर्थः प्रश्नः, कस्याः भाषायाः काव्यसौन्दर्यम् अनुपमम्. The beauty of the poetry is so good in which language? In which language you will find beautiful poetry? कस्याः भाषायाः काव्यसौन्दर्यम् अनुपमम्. उत्तरं संस्कृतभाषायाः, संस्कृतभाषायाः. अन्तिमः प्रश्नः, काः अभ्युदयाय प्रेरयन्ति. काः अभ्युदयाय प्रेरयन्ति. Who inspire you for better living, for your prosperity, for your progress. Who inspire you for your progress? काः अभ्युदयाय प्रेरयन्ति. उत्तरं सूक्तयः. उत्तरं सूक्तयः. सूक्तयः अभ्युदयाय प्रेरयन्ति. पुनरेकवारं पठामि. का भाषा प्राचीनतमा. उत्तरं संस्कृतभाषा. शून्यस्य प्रतिपादनं कः अकरोत्. उत्तरम् आर्यभटः. कौटिल्येन रचितं शास्त्रं किम्. उत्तरम् अर्थशास्त्रम्. कस्याः भाषायाः काव्यसौन्दर्यम् अनुपमम्. उत्तरं संस्कृतभाषायाः. काः अभ्युदयाय प्रेरयन्ति. उत्तरं सूक्तयः. सूक्तयः इति उत्तरम्. अनन्तराभ्यासं पश्यामः. प्रश्नानाम् उत्तराणि एकवाक्येन लिखत. प्रश्नानाम् उत्तराणि एकवाक्येन लिखत. संगणकस्य कृते सर्वोत्तमा भाषा का अस्ति. Now you have to write the answers in full sentence. संगणकस्य कृते सर्वोत्तमा भाषा का अस्ति. Which is the most suitable language for computers? जानन्ति वा? उत्तरं लिखन्तु. संगणकस्य कृते सर्वोत्तमा भाषा संस्कृतभाषा. संगणकस्य कृते सर्वोत्तमा भाषा संस्कृतभाषा. द्वितीयः प्रश्नः, संस्कृतस्य वाङ्मयं कैः समृद्धमस्ति. संस्कृतस्य वाङ्मयं कैः समृद्धमस्ति. पश्यामः उत्तरं. संस्कृतस्य वाङ्मयं वेदैः, पुराणैः, नीतिशास्त्रैः, चिकित्साशास्त्रादिभिश्च समृद्धमस्ति.
अत्र पश्यन्तु संस्कृतस्य वाङ्मयं वेदैः कैन यू सी द कर्सर वेदैः पुराणैः नीतिशास्त्रैः चिकित्साशास्त्रादिभिश्च समृद्धमस्ति पुनरेकवारं पश्यन्तु संस्कृतस्य वाङ्मयं वेदैः पुराणैः नीतिशास्त्रैः चिकित्साशास्त्रादिभिश्च समृद्धम् अस्ति. I hope you got the answer. संस्कृतस्य वाङ्मयं वेदैः पुराणैः नीतिशास्त्रैः समृद्धम् अस्ति. संस्कृतं किं शिक्षयति? What do you learn from Sanskrit? What does Sanskrit teach you? संस्कृतं किं शिक्षयति? संस्कृतं सर्वेषु आत्मवत् व्यवहारं शिक्षयति. सर्वभूतेषु आत्मवत् व्यवहारं कर्तुं संस्कृतभाषा सम्यक् शिक्षयति. पश्यन्तु सर्वभूतेषु आत्मवत् व्यवहारं कर्तुं संस्कृतभाषा सम्यक् शिक्षयति. संस्कृतभाषा सर्वभूतेषु आत्मवत् व्यवहारं कर्तुं शिक्षयति. I hope you got it. इतोपि अग्रे अस्माभिः संस्कृतं किमर्थं पठनीयम्? Why should we study Sanskrit? To get better marks? Is it? संस्कृतम् अस्माभिः संस्कृतम् अवश्यमेव पठनीयम्. तेन मनुष्यस्य समाजस्य च परिष्कारः भवेत्. अस्माभिः संस्कृतम् अवश्यमेव पठनीयं. तेन मनुष्यस्य समाजस्य च परिष्कारः भवेत्. प्राप्तं? पुनरेकवारं वदामि, शृण्वन्तु. संगणकस्य कृते का भाषा सर्वोत्तमा? संगणकस्य कृते सर्वोत्तमा भाषा का? उत्तरं संगणकस्य कृते सर्वोत्तमा भाषा संस्कृतभाषा. संस्कृतस्य वाङ्मयं कैः समृद्धमस्ति? संस्कृतस्य वाङ्मयं वेदैः पुराणैः नीतिशास्त्रैः चिकित्साशास्त्रादिभिश्च समृद्धम् अस्ति. संस्कृतं किं शिक्षयति? संस्कृतं सर्वभूतेषु आत्मवत् व्यवहारं शिक्षयति. अस्माभिः संस्कृतं किमर्थं पठनीयम्? अस्माभिः संस्कृतं किमर्थं पठनीयम्? अस्माभिः संस्कृतम् अवश्यमेव पठनीयं. तेन मनुष्यस्य समाजस्य च परिष्कारः भवेत्. एवम् अद्य अस्माभिः अभ्यासत्रयं पठितं वर्तते. अनन्तरकक्षायाम् अग्रिम अभ्यासं पठिष्यामः. भवतु शुभदिनं, भवतु अनुदिनं. धन्यवादः.